श्रीगुरुभ्यो नमः। वागीशाद्या सुमनसः सर्वार्थानामुपक्रमे यं नत्वा कृतकृत्याः स्युः तं नमामि गजाननं। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। प्रथमाध्यायस्य प्रथमे पादे षष्ठम अधिकरणम् शब्द नित्यत्वाधिकरणम्। पूर्वस्मिन् अधिकरणे आगमस्य धर्मे प्रामाण्यं नास्ति इति पूर्वपक्षिणा आशंकितम्। तत्रापि विशिष्य अबोधकत्वरूपम् अप्रामाण्यम् अन्यसापेक्षत्वरूपम् अप्रामाण्यं वर्तते इति पूर्वपक्षिणा आशंकितम्। तद्वयं नास्ति इति निराकृत्य आगमस्य धर्मे प्रामाण्यम् अस्ति इति सिद्धान्तिना व्यवस्थापितम्। तदधुना पूर्वपक्षी प्रकारान्तरेण आगमस्य अप्रामाण्यं कथयितुं प्रवर्तते। अतः द्वितीयाधिकरणेन सह अस्यापि आक्षेपिकी संगतिः वर्तते इति ज्ञातव्यम्। अस्मिन् अधिकरणे विषय निरूपणार्थं निरूपित विषय संग्रहार्थं श्लोकद्वयं रचितं वर्तते। कथं? विद्यादिरूपो यः शब्दः सो नित्योऽथा विनश्वरः अनित्यो वर्णरूपत्वात् वर्णे जन्मोपलम्भनात् अबाधित प्रत्यभिज्ञा बलाद्वर्णस्य नित्यता उच्चारण प्रयत्नेन व्यज्यते सौ न जन्यते इति। अस्मिन् अधिकरणे विषय निरूपण शैली एवमस्ति। आदौ वैयाकरणानां मत निरूपणं तन्मत खण्डनं नैयायिकरीत्या क्रियते। ततः परं नैयायिकानां मतं मीमांसकैः खण्ड्यते इति क्रमः वर्तते। कुतः एवं निरूपणं क्रियते? किं सौलभ्यं वर्तते तत्र निरूपणे? किं वा अवगन्तॄणां सौलभ्यं तत्र वर्तते, सौकर्यं वर्तते इति चेत् वैयाकरणाः शब्दस्य नित्यत्वम् अङ्गीकुर्वन्ति। तस्मिन् विषये मीमांसकैः सह तेषां विप्रतिपत्तिर्नास्ति। मीमांसकानामपि मते शब्दः नित्यः एव। परन्तु वैयाकरणाः अतिरिक्त शब्दम् अङ्गीकुर्वन्ति। इत्युक्ते शब्दः इति कश्चन अतिरिक्तः पदार्थः न वर्णरूपः तेषां मते स्फोटः इति उच्यते। रामः इत्यत्र रेफा कश्चन वर्णः आकारः इति अस्माभिः उच्यते किल? तथा नास्ति। राम इति श्रवणानन्तरं यद् ज्ञानम् उत्पद्यते तस्मिन् ज्ञाने विषयः कः इत्युक्ते न एते वर्णाः, किन्तु कश्चन अतिरिक्तः स्फोटः स एव शब्द इति व्यवह्रियते इति तेषां वैयाकरणानां मतं वर्तते। कुतः ते एवम् अङ्गीकुर्वन्ति? श्रूयमानस्य अनुभूयमानस्य वर्णस्य किमर्थं शब्दव्यवहारं न अङ्गीकुर्वन्ति? वर्णः एव शब्दः इति किमर्थं न अङ्गीकुर्वन्ति इति चेत् एते वर्णाः अनित्याः। अस्माकं तु मते शब्दः नित्यत्वेन अपेक्षितः वर्तते। तस्मात् अनुभूयमानस्य वर्णस्य नित्यत्वं यस्मान् नास्ति तस्मात् कश्चन अतिरिक्तः पदार्थः शब्दत्वेन अस्माभिः अङ्गीक्रियते, शब्दरूपेण अङ्गीक्रियते, स एव स्फोटः इत्युच्यते इति तेषां मतं वर्तते। वैयाकरणानाम् इदं यन्मतं वर्तते तस्य खण्डनं नैयायिकैः क्रियते। कुतः? वर्णः एव शब्दः, न तु अतिरिक्तः कश्चन पदार्थः। अतिरिक्तपदार्थस्य अङ्गीकरणे किमपि प्रयोजनं नास्ति। यदर्थं भवता अतिरिक्तत्वम् अङ्गीक्रियते, अतिरिक्तपदार्थस्य अङ्गीकारः क्रियते, तत् विद्यमानेनैव
कार्यनिर्वाहः भवति इत्यतः व्यर्थं भवति इति नैयायिकाः कथयन्ति। तथा च नैयायिकाः वैयाकरणानां मतं खण्डयन्ति, शब्दस्य अनित्यत्वं वदन्ति, एवं श्रूयमाणवर्णाः एव शब्दाः इति नैयायिकैः उच्यते। एवं रूपेण वैयाकरणानां मतं खण्डयित्वा नैयायिकः यदा स्थितः तदानीं नैयायिकानां मतं मीमांसकैः खण्ड्यते। तत्रापि वर्णाः एव शब्दाः, तस्मिन् विषये नैयायिकैः सह मीमांसकानां विरोधः नास्ति। तर्हि कस्मिन् विषये? शब्दः अनित्यः इति नैयायिकाः वदन्ति किल, तस्मिन् विषये विप्रतिपत्तिर्वर्तते। तथा च मीमांसकैः तेषां मतं खण्डयित्वा शब्दस्य नित्यत्वं साधयन्ति। एवं रूपेणैव अस्य अधिकरणस्य रचना प्रणालिः, निरूपण प्रणालिः वर्तते। तत्र प्रथमा पंक्तिः, शब्द नित्यत्ववादिनः वैयाकरणाः तावत् एवं मन्यन्ते। शब्द नित्यत्ववादिनः के वर्तन्ते? वैयाकरणाः। ते एव शब्दः नित्यः इति वदन्ति। अधुना तु मीमांसकानां मतेपि नित्यत्वम् अस्ति। तेपि शब्द नित्यत्ववादिनः एव। अथापि अत्र वैयाकरणाः किमर्थमुच्यन्ते शब्द नित्यत्ववादिनः इत्युक्ते नैयायिकैः तत् खण्डनीयं किल। अतः नैयायिकैः वैयाकरणानां मतम् आदौ अनुद्यते। अनुवादवेलायां वैयाकरणानां मतं किम् अस्ति इति निरूपणीयम्। अतः तेषां वैयाकरणानामेव उल्लेखः शब्दनित्यत्ववादिनः इति शब्देन क्रियते। शब्दनित्यत्ववादिनः वैयाकरणाः तावत् एवं मन्यन्ते। किं मन्यन्ते? वर्णसमूहश्रवणानन्तरम् इदम् एकं पदम् इति प्रत्ययः मानसप्रत्यक्षेण उत्पद्यते। रामः इति शब्दं स्वीकुर्मः। रेफोत्तर आकारोत्तर मकारोत्तर अकारोत्तर विसर्गः। एतेषां वर्णानां श्रवणानन्तरम् इदम् एकम् इति पदम्, इदम् एकं पदम् इति ज्ञानं प्रत्ययः उत्पद्यते। रेफश्रवणे वा आकारश्रवणे वा इदम् एकं पदम् इति बुद्धिर्न जायते। समग्र वर्णसमूहश्रवणानन्तरम् पंचानां वर्णानां रेफोत्तर आकारोत्तर मकारोत्तर अकारोत्तर विसर्ग श्रवणानन्तरमेव इदम् एकं पदम् इति बुद्धिर्जायते। तर्हि वर्णातिरिक्तः कश्चन शब्दः इत्युक्ते वर्णातिरिक्तं किञ्चित् पदम् अस्ति इति ज्ञायते। तत्पदं किम् अस्ति? सः शब्दः कः अस्ति? न वर्णः, किन्तु अतिरिक्तः। कुतः? एते वर्णाः अनित्याः। एतद् अतिरिक्ततया एव अस्माभिः बुध्यते। अतः वर्णानां समूह श्रवणानन्तरम् अस्माकं या बुद्धिर्जायते तस्यां बुद्धिः कः विषयः इत्युक्ते वर्णव्यतिरिक्तः शब्दः स्फोटाख्यः स एव विषयः इति ते वदन्ति। वर्ण समूह श्रवणानन्तरम् इदम् एकं पदम् इति प्रत्ययः ज्ञानं बुद्धिः केन प्रमाणेन? मनसा, मानस प्रत्यक्षेण उत्पद्यते। तस्य च प्रत्ययस्य वर्ण व्यतिरिक्तः कश्चन स्फोटनामकः पदार्थः विषयः। तादृश प्रत्यये इदम् एकं पदम् इति प्रत्ययः ज्ञानं। तादृश ज्ञाने कः विषयः इत्युक्ते वर्णाः न विषयाः। तदतिरिक्तं किञ्चित् स एव स्फोटः पदार्थः इत्युच्यते। तस्य च प्रत्ययस्य वर्णव्यतिरिक्तः वर्णातिरिक्तः कश्चन पदार्थः कश्चित् स्फोटनामकः पदार्थः विषयः स च नित्यः। वैयाकरणानां मते शब्दः नित्यः अपेक्षितः, वर्णानां तु तादृश नित्यत्वं नास्ति। अतः अतिरिक्त पदार्थः तैः अंगीकृतः, स च नित्यः। स एव शब्दः न तु वर्णाः इति। एतावत्पर्यन्तं
वैयाकरणानां मतस्य अनुवादः कृतः। तदेतत् नैयायिकादयः न सहन्ते। वर्णेषु एव एकार्थावच्छेद उपाधिना पादैक्यबुद्धेः उपपत्तौ वर्णातिरिक्तस्फोटकल्पना निरर्थिका। नैयायिकाः किं कथयन्ति? र इति शब्दश्रवणे इदम् एकं पदमिति बुद्धिर्न जायते, परन्तु पञ्चानां वर्णानां समूहश्रवणानन्तरम् इदम् एकं पदमिति बुद्धिः उत्पद्यते। यस्मात् तस्मात् वर्णातिरिक्तः कश्चन पदसंज्ञः वर्तते, पदार्थः। स एव पदार्थः शब्दशब्देन उच्यते। स एव शब्दः, वर्णातिरिक्तः स्फोटः एव शब्दः इति भवद्भिः उच्यते। किमर्थं तत्? वर्णातिरिक्तपदार्थस्य भासमानत्वात्, पदत्वेन भासमानत्वात् इति भवता उच्यते। वैयाकरणैः भवद्भिः उच्यते। इदं सम्यक् नास्ति। र इति श्रवणे पदबुद्धिर्न जायते इत्युक्तम्, अथापि रामः इत्युक्ते पदबुद्धिर्जायते। कुतः जायते? ते एव वर्णाः किल इति चेत् तत्र वर्णेषु एकार्थावच्छेद उपाधिना, तत्र उपाधिः कश्चन कल्प्यते नैयायिकैः। एकार्थप्रतीतिः भवति किल। एतेषां वर्णानां एकार्थबोधकत्वम् अस्ति, रामरूप अर्थबोधकत्वम् अस्ति इति यः उपाधिः, तेनैव कार्यनिर्वाहः भवति। एतदर्थम् अतिरिक्तपदार्थस्य अङ्गीकारः नावश्यकः इति नैयायिकाः वदन्ति। वर्णेषु एव एकार्थ अवच्छेद उपाधिना, पश्यन्तु, राम इति श्रवणे अपि इदम् एकं पदम् इति बुद्धिर्न जायते। रामः इति श्रवणे तु जायते। कुतः? एते वर्णाः मिलित्वा एकमर्थं बोधयन्ति। तर्हि एकार्थ अवच्छेदकत्वम् एतेषां वर्तते, बोधकत्वम् एतेषां वर्णानां वर्तते। तर्हि एकार्थबोधकत्वम् अयमेव उपाधिः। एवमस्तु इति नैयायिकाः वदन्ति। इतोपि किञ्चित् वक्तव्यम् इत्युक्ते, नैयायिकानां मतरीत्या रामः इति सुप्रत्ययान्तं पदम् अथवा गच्छति इति तिङ् प्रत्ययान्तं गतम् इदमेव एकं पदमिति न, अर्थवत् पदं वर्तते। इत्युक्ते राम इति प्रातिपदिकमपि एकः शब्दः, एकं पदम्। कुतः? राम इति श्रवणेन, प्रातिपदिकश्रवणेन कस्यचित् अर्थस्य उपस्थितिर्भवति चेत् सः एकः शब्दः। सुप्तिङन्तं पदम् इति नियमस्तु वैयाकरणानामेव वर्तते, न तु नैयायिकानाम्। अर्थवत् पदं तावदेव। तर्हि अत्र उपाधिः कश्चन वर्तते, तेनैव निर्वाहः, कार्यनिर्वाहः भवति इति नैयायिकानाम् अभिप्रायः। वर्णेषु एव एकार्थावच्छेद उपाधिना पादैक्यबुद्धेः उपपत्तौ वर्णातिरिक्तस्फोटकल्पना निरर्थिका। तस्मात् वर्णानामेव शब्दत्वम्। शब्दः इत्युक्ते वर्णः एव शब्दः। वर्णाश्च प्रतिपुरुषं प्रति उच्चारणञ्च जन्म विनाशवन्तः उपलभ्यन्ते। अधुना एतावता किं निरूपितम् इत्युक्ते, वर्णः एव शब्दः, न तु अतिरिक्तः कश्चन पदार्थः इति नैयायिकैः निरूपितम्। तदुपरि सः किं कथयति? वर्णः अनित्यः। कुतः तथा उच्यते? पुरुषप्रयत्नेन वर्णः जायते। यस्मात् वर्णः जन्यः तस्मात् अनित्यः सः। वर्णाश्च प्रतिपुरुषं प्रत्युच्चारणञ्च। प्रतिपुरुषं वर्णाः भिद्यन्ते, प्रत्युच्चारणञ्च इत्युक्ते रामेण
कश्चन शब्दः उक्तः, गकारः उक्तः, लक्ष्मणेनापि गकारः उक्तः, रामेण उक्तः गकारः अन्यः, लक्ष्मणेन उक्तः अन्यः, पुरुषभेदः वर्तते इति उदाहरणम् उच्यते। अग्रे पश्यन्तु, रामेणैव अधुना त्रिवादने गकारः उक्तः, सः अन्यः, पुनः चतुर्वादने रामेणैव अन्यः गकारः उक्तः, सः अन्यः। अधुना उच्चारणभेदात् वर्णभेदः, पूर्वं तु पुरुषभेदात् वर्णभेदः उक्तः, अधुना उच्चारणभेदात् वर्णभेदः इत्येवं रूपेण प्रतिपुरुषं प्रत्युच्चारणं च जन्म विनाशवन्तः उपलभ्यन्ते वर्णाः। तस्मात् अनित्यः शब्दः तस्य च। पश्यन्तु, एतावता वैयाकरणानां मतं खण्डितं, तेन मीमांसकानां कः क्लेशः इत्युक्ते, एतेषां मीमांसकानां मते शब्दः नित्यः। किमर्थं शब्दः नित्यः इति वक्तव्यं? शब्दस्य अनित्यत्वमपि अस्तु इति चेत् तथा नास्ति। शब्दस्य अनित्यत्वे कारणदोषाः भवेयुः इत्युक्ते, शब्दः यदि अनित्यः तर्हि वेदः अपि अनित्यः। शब्दसमूहत्वात्, शब्दराशिः एव वेदः, तर्हि तस्यापि अनित्यत्वं प्रसज्येत, अनित्यत्वम् अस्तु इति वक्तुं न शक्यते। तदानीं किं भवति? केन एते सर्वेपि वेदाः उक्ताः इति प्रश्नाः भवेयुः। सः कथं जानाति एतत् सर्वम् इति प्रश्नः। अनित्यत्वे एतादृशदोषाः बहवः भवेयुः इति मीमांसकानां कश्चन क्लेशः वर्तते। तदेव अत्र निरूपयति। तस्य च शब्दस्य अनित्यत्वे कारणदोषसम्भवात् विधेः अप्रामाण्यम्, अनित्यत्वप्रयुक्तम् अप्रामाण्यं प्रसज्यते इति पूर्वपक्षः। इतः परं सिद्धान्तः उच्यते। बहुभिः पुरुषैः प्रत्येकं बहुकृत्व उच्चारिते गोशब्दे ते एव इमे गकारादयः वर्णाः इति अबाधित प्रत्यभिज्ञा जायते। बहुभिः पुरुषैः गकारः उक्तः, रामेण, लक्ष्मणेन, भरतेन, शत्रुघ्नेन। अथापि रामेण यः गकारः उक्तः स एव गकारः लक्ष्मणेन उक्तः। अन्यथा रामेण उक्त गकारः यदि अन्यः लक्ष्मणोक्त गकारापेक्षया, तर्हि तेन यत् पदं जायते तेन पदेन शाब्दबोधः नैव भवति, तदर्थावगतिर्न भवति। कुतः? मया अन्येन कृत अन्येनोक्त रामशब्दस्य अर्थः गृहीतः, सम्बन्धग्रहः जातः। अधुना यः नूतनः कश्चन पुरुषः सः रामः इति वदति चेत्, पश्यन्तु, बाल्ये वयसि मया घटशब्दस्य अर्थः कः इति मम पितुः सकाशात् मया ज्ञातं। मम पितुः यत् पदं घटपदं वर्तते तस्य अर्थः कः इति मया गृहीतः। अधुना तु अन्यः कश्चन बालकः आगत्य वदति घटः इति, तस्य कः अर्थः? न पूर्वोक्त घटशब्दस्य यः अर्थः स एव। कुतः? सः शब्दः अन्यः, मम पित्रा उच्चरितः शब्दः अयं तु अन्यः इति भवेत्। परन्तु तथा प्रतीतिर्नास्ति लोके। रामेण यः गकारः उक्तः स एव गकारः लक्ष्मणेनापि उक्तः इत्येव लोके अनुभवः वर्तते। तदेव वदति, बहुभिः पुरुषैः, भिन्न भिन्न पुरुषैः प्रत्येकं बहुकृत्वः, बहुकृत्व इत्युक्ते बहुवारम् इत्यर्थः, बहुकारम् उच्चरितेऽपि गोशब्दे ते एव इमे गकारादयः। अस्माकं बुद्धिः कीदृशी भवति? ज्ञानं। पूर्वं यः रामेण उक्तः गकारः स एव अयं गकारः लक्ष्मणेन उक्तः अपि इति प्रत्यभिज्ञा। तदपि कीदृशी प्रत्यभिज्ञा? अबाधित प्रत्यभिज्ञा वर्तते। तत्र कोऽपि बाधः नास्ति। तस्मात् अबाधित प्रत्यभिज्ञा बलात् वर्णाः नित्याः इति ज्ञायते। तर्हि वर्णानां नित्यत्वे मुख्या युक्तिः का अस्ति इति चेत् अबाधित प्रत्यभिज्ञा एव। तदेव अत्र उक्तं, ते एव इमे गकारादयः वर्णाः इति अबाधित प्रत्यभिज्ञा जायते। तद्बलात् प्रत्यभिज्ञा बलात् नित्याः वर्णाः। न च
वर्णानां जन्माभावे बहुकृत्व उच्चारण प्रयत्नः व्यर्थः इति शङ्कनीयम्। तत् प्रयत्नस्य व्यञ्जकत्व अङ्गीकारात्। कदाचित् मीमांसकानाम् उपरि नैयायिकानां प्रश्नः स्यात्, यदि शब्दः वर्णः वर्णरूपशब्दः नित्यः तर्हि बहुकृत्व उच्चारणं बहुवार उच्चारणं किमर्थं? मया अधुना रामः इति उच्चारणं कृतम्। अयं तु शब्दः नित्यः, तर्हि श्वः अपि अनेनैव शब्देन व्यवहारः भवति। मया पुनः रामः इति वक्तव्यम् इति आवश्यकता नास्ति किल इति प्रश्नः। परन्तु तथा लोके नास्ति। रामम् आह्वय इति मया अद्य उक्तम्। यदि पुनः श्वः तस्य आह्वानं कर्तुम् इच्छा मम अस्ति तर्हि रामम् आह्वयति पुनः एव वदामि। ह्यः मया तद्वाक्यं प्रयुक्तम्, अद्यापि तेनैव वाक्येन व्यवहारः सङ्गच्छते इति वक्तुं न शक्यते। तथा लोके न दृश्यते, पुनः उच्यते एव। किमर्थं तथा उच्चारणं? भवतां तु मीमांसकानां मते शब्दः नित्यः इति किल उक्तम् इति प्रश्नः भवेत् नैयायिकपक्षतः। तथा न प्रष्टव्यम्। कुतः? उच्चारणं शब्दस्य जनकं नास्ति, किन्तु अभिव्यञ्जयति, शब्दम् अभिव्यञ्जयति। उदाहरणतया किञ्चित् पश्यामः। अस्मिन् प्रकोष्ठे कश्चन घटः वर्तते। अधुना तमसा आवृतः अयं प्रकोष्ठः। ईषदपि तत्र अवलोकः प्रकाशः नास्ति इति चिन्तयन्तु। अधुना मया कश्चन दीपः प्रज्वालितः, घटः दृष्टः। अधुना दीपेन घटः अभिव्यक्तः अथवा उत्पादितः वा इति चेत् उत्पादितः तावदेव। पुनः अहं तमेव घटं द्रष्टुम् इच्छामि चेत् पुनः दीपप्रज्वालनं कर्तव्यमेव भवति, अन्यथा न भवति। बहुवारं मया यदा यदा मम इच्छा वर्तते घटं द्रष्टुं, तदानीं दीपप्रज्वालनं क्रियते। असकृत् दीपप्रज्वालनेन बहुवारं घटः उत्पादितः इत्यर्थः वा, बहुवारं घटः प्रकाशितः अभिव्यक्तः इत्यर्थः वा इति चेत् सर्वे वयं वदामः दीपेन घटः प्रकाशितः न उत्पादितः। तद्वदेव उच्चारणेन शब्दः अभिव्यज्यते, प्रकाश्यते, न जायते। तावता उच्चारणजन्यः शब्दः इति नार्थः। यदा यदा शब्देन व्यवहारः कर्तव्यः भवति तदा तदा उच्चारणं कर्तव्यम्। अभिव्यञ्जनीयः अस्ति शब्दः चेत् अवश्यम् उच्चारणं कर्तव्यम्। तर्हि उच्चारणेन शब्दः न जायते, केवलम् अभिव्यज्यते। इदमेव उत्तरं। पश्यन्तु। न च वर्णानां जन्माभावे बहुकृत्व उच्चारण प्रयत्नः व्यर्थः इति न शङ्कनीयम्। कुतः? तत् प्रयत्नस्य व्यञ्जकत्व अङ्गीकारात्। प्रयत्नः इत्युक्ते अत्र उच्चारणम् इत्यर्थः। उच्चारणरूपप्रयत्नः। उच्चारणरूपप्रयत्नः किं करोति? शब्दम् अभिव्यञ्जयति, न जनयति। एवं सति पुरुषभेदात् उच्चारणभेदाच्च यथायोगम् उदात्तादिभेदैः पटु मृदुत्वादिभेदैश्च उपेतान् ध्वनिविशेषान् उत्पाद्य चरितार्थाः भविष्यन्ति। दीर्घम् एकं वाक्यम्। अस्मिन् वाक्ये किम् उक्तम्? प्रयत्नाः, उच्चारणप्रयत्नाः किं कुर्वन्ति, किं कृत्वा चरितार्थाः भवन्ति इति चेत् पुरुषभेदात् उच्चारणभेदाच्च यथायोगम् इत्युक्ते तत्तत् पुरुषसामर्थ्यानुरोधेन उच्चैः वा शनैः वा कथमपि एवम् उदात्तादिस्वरभेदेन वा पटु मृदु, कश्चन रुक्षतया भाषणं करोति, कश्चन मृदुतया करोति। तद् व्यक्तिगतसामर्थ्यापेक्षात् एवं वर्तते। सामर्थ्यापेक्षया एवं भेदः लोके दृश्यते। पटु मृदुत्वादि भेदैश्च उपेतान् ध्वनि विशेषान्, वर्ण अभिव्यञ्जक ध्वनि विशेषाः
उत्पाद्यन्ते उच्चारण प्रयत्नेन एवं उत्पाद्य चरितार्थाः भवन्ति प्रयोजनवन्तः वर्तन्ते उच्चारण प्रयत्नाः उच्चारणं तादृश ध्वनिमेव उत्पादयति न तु शब्दम् उत्पादयति चरितार्थाः भवन्ति तस्मात् नित्ये शब्दे कारणदोषाभावात् न अस्ति अप्रामाण्यं कारणदोषाः इत्युक्ते के वर्तन्ते यदि शब्दः अनित्यः तर्हि केनचित् पुरुषेण सह शब्दः उक्तः स्यात् तादृश यत्नः पुरुष अधीनः भवति सः अन्यथा अन्यथा किमपि कृतं वा भवेत् सः इति कारणदोषाः भवेयुः तादृश कारणदोषाः शब्दे अधुना न वर्तन्ते कुतः शब्दस्य नित्यत्वात् इति अस्मिन् अधिकरणे साधितम् अत्र श्लोकस्य अर्थः उच्यते विद्यादिरूपः यः शब्दः सः अनित्यः अथवा अविनश्वरः अनित्यः इति तु पूर्वपक्षः अविनश्वरः इत्युक्ते नित्यः नित्यम् इत्यर्थः सिद्धान्तः तथा च पादद्वयेन संशयः प्रदर्शितः वर्तते अनित्यो वर्णरूपत्वात् इति पूर्वपक्षः शब्दः अनित्यः वर्णरूपत्वात् वर्णे जन्मोपलम्भनात् वर्णरूपत्वे अपि शब्दस्य नित्यत्वमस्तु इति चेत् न अनित्यत्वमेव तस्य सम्पत्स्यते कुतः जन्मोपलम्भनात् जन्यमानत्वात् इति पूर्वपक्षी कथयति युक्तिम् अधुना सिद्धान्ती स्वकीयं मतं व्यवस्थापयति अबाधित प्रत्यभिज्ञा बलाद्वर्णस्य नित्यता वर्णस्य नित्यता कुतः कस्मात् कारणात् अबाधित प्रत्यभिज्ञा बलात् इति हेतु तर्हि उच्चारण प्रयत्नस्य वैयर्थ्यं स्यात् किल इति चेत् तथा नास्ति उच्चारण प्रयत्नेन असौ व्यज्यते न जन्यते असौ शब्दः उच्चारण प्रयत्नेन व्यज्यते प्रकाश्यते न जन्यते शब्दः न जन्यते इति अधिकरणस्य संग्रहः इतः परम् अग्रिमम् अधिकरणं सप्तमं वाक्याधिकरणं वर्तते अस्मिन् अधिकरणे वाक्यस्य विशिष्टार्थबोधकत्वम् इति यदस्ति तत्र अनित्यतां सम्पादयितुम् इच्छति पूर्वपक्षी तथा च अत्रापि आक्षेपिकी संगतिः एव वर्तते आगमस्य अप्रामाण्यं कथयितुमेव पूर्वपक्षिणा यत्नः क्रियते अस्मिन्नपि अधिकरणे श्लोकद्वयम् अस्ति वेदवाक्यममानं स्यात् मानं वा नास्य मानता पृथक् संगत्यपेक्षायाम् अनपेक्षत्ववर्जनात् वेदेऽपि लोकवन्नैव वाक्यार्थे संगतिः पृथक् गृहीतव्या ततो वाक्यं प्रमाणं नैरपेक्ष्यतः अधुना पंक्तेः अर्थः आदौ उच्यते यद्यपि वर्णानां नित्यत्वात् एकार्थावच्छेदकस्य पदस्यापि वर्णरूपतया नित्यत्वात् वर्णपदद्वारा वेदस्य कारणसापेक्षत्वं नास्ति तथापि अग्निहोत्रं जुहुयात् स्वर्गकामः इत्यादि वाक्यस्य वाक्यार्थे संगतिग्रहणम् अपेक्षितम् ततः नैरपेक्ष्याभावात् प्रामाण्यं नास्ति इति प्राप्ते पश्यन्तु शब्दः नित्यः मीमांसकानां मते तदर्थोऽपि नित्यः इत्युक्ते घटशब्दस्य गोशब्दस्य वा गोशब्दस्य गोत्वमर्थः जातिः जातु शक्तिः अङ्गीक्रियते एतैः सा नित्या वर्तते तथा च शब्दः नित्यः तदर्थोऽपि नित्यः तयोः सम्बन्धोऽपि नित्यः मीमांसकानां मते शब्दः सम्बन्धिनोः नित्यत्वात् सम्बन्धः वर्तते किल सम्बन्धिनौ द्वौ शब्दः अर्थः शब्दस्य अर्थस्य च सम्बन्धिनोः नित्यत्वात् तयोः यः सम्बन्धः सोऽपि नित्यः तथा च पद पदार्थयोः नित्यत्वं तयोः यः सम्बन्धः तस्यापि नित्यत्वम् अङ्गीकृतं भवतु तर्हि शब्द
शब्द अनित्यत्वम् उक्त्वा अप्रामाण्यं कथयितुं न शक्यते इत्यागतम्। अतः पूर्वपक्षी किं कथयति, वाक्यार्थस्तु पद पदार्थ अपेक्षया भिन्नः। अभिप्रायः कः, एकस्मिन् वाक्ये बहूनि पदानि भवन्ति, परस्परं तदर्थानाम् अन्वयः अपेक्षितः, स एव वाक्यार्थः इत्युच्यते। तादृश सम्बन्धग्रहः यः अस्ति सः कृत्रिमः। कुतः? सः अपेक्षावशात् जायते सः सम्बन्धः। पश्यन्तु, रामः घटम् आनयति इति वर्तते। घटशब्दस्य अर्थः घटः, अं पदार्थस्य कर्मत्वम् अर्थः घटनिष्ठं कर्मत्वम् इति उभयोर्मध्ये कश्चन सम्बन्धः वर्तते। वृत्तित्वं तद्वृत्तित्वम् इत्युच्यते। इत्युक्ते घटवृत्तित्वं कर्मत्वं वृत्तित्वं, तत्र मध्ये यः सम्बन्धः प्रविष्टः सः सम्बन्धविधया भासते। एवमेव अधुना अयं तु खण्डवाक्यार्थः इत्युच्यते। कुतः? इतोपि अस्मिन्नेव वाक्ये अन्यानि पदानि वर्तन्ते, तेषां सर्वेषामपि क्वचित् अन्वयः वक्तव्यः। नैयायिकरीत्या उच्यते चेत् रामः यः वर्तते सः प्रथमान्तपदोपस्थाप्यः अस्ति इति कृत्वा तत्रैव सर्वेषाम् अन्वयः, तस्यैव मुख्यविशेष्यत्वम् अङ्गीक्रियते। प्रथमान्तार्थस्य मुख्यविशेष्यत्वम् अङ्गीक्रियते इति कृत्वा तत्र समन्वयः वक्तव्यः। तथा च आनयनानुकूल घटकर्मक आनयनानुकूल कृत्याश्रयः रामः इति अखण्डवाक्यार्थः बोधः भवति। एतादृश परस्पर अन्वयः तु कृत्रिमः। इदं किमर्थम् उच्यते? यद्यपि भवद्भिः शब्दः नित्यः इति व्यवस्था कृता, अथापि वाक्यार्थ बोधार्थम् इत्युक्ते शाब्दबोधार्थम् अन्वयार्थं यः सम्बन्धग्रहः परस्पर सम्बन्धग्रहः अपेक्षितः सः सापेक्ष्यः। पश्यन्तु, अस्माभिः शब्दः धर्मे प्रमाणमिति नोच्यते। चोदना अर्थात् विधिवाक्यं, तत्रापि विशिष्य विधिः, परन्तु समग्रस्यापि वाक्यस्य अर्थः अपेक्षितः। अग्निहोत्रं जुहुयात् स्वर्गकामः इति विधिवाक्यं, तस्य वाक्यस्य अन्वयबोधार्थं शाब्दबोधार्थं अन्यसापेक्षता अस्ति इति पूर्वपक्षी पृच्छति। पश्यन्तु, यद्यपि वर्णानां नित्यत्वात् वर्णघटितस्यैव पदत्वाच्च उभयोः नित्यत्वं वर्तते। उभयोः इत्युक्ते वर्णस्य तद्घटितपदस्य वा नित्यत्वम् अस्ति। यद्यपि वर्णानां नित्यत्वात् एकार्थावच्छेदकस्य पदस्यापि वर्णरूपतया, पदमिति तु वर्णातिरिक्तं किञ्चित् नास्ति, वर्णसमूहः एव, अतः पदस्यापि वर्णरूपतया नित्यत्वात् वर्णपदद्वारा वेदस्य कारणसापेक्षत्वं नास्ति। तेन सापेक्षत्वरूपम् अप्रामाण्यं न भवति, वयमपि अङ्गीकुर्मः नैयायिकाः। परन्तु तथापि एवं स्थिते अपि अग्निहोत्रं जुहुयात् स्वर्गकामः इत्यादि वाक्यस्य वाक्यार्थे संगतिग्रहणम् अपेक्षितं। परस्पर अन्वये संगतिग्रहः अपेक्षितः, सः सापेक्षः। ततः नैरपेक्ष्य अभावात् सापेक्षत्वात् प्रामाण्यं नास्ति, विधिवाक्यस्य प्रामाण्यं नास्ति इति प्राप्ते। सिद्धान्तः उच्यते, लोके गामानय इत्यादि वृद्धप्रयोगे पद पदार्थयोः एव संगतिः गृह्यते। वाक्यं तु आकांक्षा योग्यता सन्निधिवशात् स्वार्थं प्रतिपादयति इति अविवादम्। इत्युक्ते गामानय इत्यत्र पदार्थसंगतिः भवति, वृद्धप्रयोगात् भवति। इत्युक्ते एकः बालकः कश्चन मध्यस्थः वर्तते, तत्र कश्चन वृद्धः, वृद्धः इत्युक्ते वयोवृद्धः इति न, व्यवहारकुशलः,
सः अन्यं प्रति वदति गाम् आनय इति वदति। तस्य वाक्यं श्रुत्वा अन्यः कश्चन यः प्रेष्यः वर्तते कार्यकर्ता सः गच्छति गाम् आनयति च। एतत् सर्वम् अयं बालकः मध्यस्थः पश्यति। तर्हि गोशब्दस्य गौः अर्थः आनयन शब्दस्य एषा क्रिया अर्थः इति सः कथञ्चित् जानाति। तर्हि संगतिं गृह्णाति, जानाति इत्यस्य संगतिं गृह्णाति। अस्य शब्दस्य अस्मिन् अर्थे शक्तिः वर्तते, अनयोः एवं रूपेण पदार्थयोः सम्बन्धः अस्ति इति जानाति, संगतिं गृह्णाति इत्यर्थः। यथा तद्वत् वाक्यं तु किं करोति इत्युक्ते आकांक्षा योग्यता सन्निधिवशात् स्वार्थं प्रतिपादयति। तत्र अन्य अपेक्षा नास्ति। तद्बोध वाक्यार्थबोधनार्थं किञ्चित् पदं नापेक्षितम्। एतेषां मीमांसकानां मते पदार्थाः एव वाक्यार्थं बोधयन्ति। अयं प्रकारः कश्चन नूतनः अस्मिन् शास्त्रे अङ्गीकृतः। कुतः नैयायिकैस्तु तथा न अङ्गीक्रियते। सम्बन्धमर्यादया भासते इति तैः उच्यते। समभिव्याहारात् भासते इति वाक्यार्थः। एतैः तु तथा न अङ्गीक्रियते। पदैः अभिहिताः पदार्थाः ते पदार्थाः लक्षणया वाक्यार्थं बोधयन्ति। कुतः तथा? किं कारणं? तात्पर्य अनुपपत्तिरेव तत्र कारणम्। किमर्थं तथा उच्यते इत्युक्ते पदैः अभिहिताः पदार्थाः तेषां तु वास्तविकं प्रयोजनं किम् अस्ति? वाक्यार्थबोधः एव वास्तविकं प्रयोजनमस्ति। घटम् इत्यत्र घटशब्दस्य घटः अर्थः, आम् शब्दस्य कर्मत्वम् अर्थः। इदं बुद्ध्वा किम् अस्ति प्रयोजनं? किमपि नास्ति। यदि घटनिष्ठं कर्मत्वम् इति कश्चन अखण्डबोधः, एवमेव समग्रवाक्यस्यापि बोधः। घटम् आनय इत्यत्र घटकर्मक आनयनानुकूल कृतिमान् इति समग्रः अर्थः चेत् घटमानयति इत्यत्र स एव वाक्यार्थः अपेक्षितः। केवलं पदात् पदार्थबोधः जातः चेत् तेन किमपि प्रयोजनं नास्ति। तर्हि स्वप्रयोजनार्थं पदार्थाः किं कुर्वन्ति? लक्षणया वाक्यार्थं बोधयन्ति इति प्रक्रिया मीमांसकैः अंगीक्रियते। तथा च अत्र वाक्यार्थबोधार्थम् अन्यसापेक्षत्वं नास्ति इति निरूपितम्। तथा च सापेक्षत्वरूपम् अप्रामाण्यं नास्ति विधिवाक्यानाम् इति सिद्धान्तः उक्तः। तदेव अत्र निरूप्यते। लोके गामानय इत्यादि वृद्धप्रयोगे पदपदार्थयोः एव संगतिः दृश्यते। तर्हि वाक्यार्थः वाक्यं तु आकांक्षा योग्यता सन्निधिवशात् स्वार्थं प्रतिपादयति इत्यभिवादं। वाक्यं स्वार्थं प्रतिपादयति, बोधयति। इति पदार्थाः वाक्यार्थं बोधयन्ति इत्यत्र तात्पर्यम्। तथा वेदवाक्यस्यापि प्रत्यायकत्वात् अनपेक्षत्वेन प्रमाणान्तर सापेक्षत्वं नास्ति इत्यतः प्रामाण्यम् अविरुद्धम्। तर्हि विधिवाक्यानां प्रामाण्यम् अस्ति इति एतावता निरूपितम्। समग्रोऽयं विषयः श्लोकद्वयेन उच्यते। वेदवाक्यम् अमानं स्यात् मानं वा इत्येतावत्पर्यन्तं संशयः। वेदवाक्यं प्रमाणं न वा न अस्य मानता इति पूर्वपक्षः। वेदवाक्यस्य प्रामाण्यं नास्ति। कुतः? पृथक् संगत्यपेक्षायां वाक्यार्थ बोधार्थं संगतिः अपेक्षिता। तदर्थम् अन्यसापेक्षत्वं वर्तते। अनपेक्षत्ववर्जनात् इत्युक्ते सापेक्षायाः अपेक्षायाः सत्वात् इति हेतुः इति पूर्वपक्षः प्रतिपादितः श्लोके। अग्रे सिद्धान्तः। वेदेऽपि लोकवत् नैव वाक्यार्थे संगतिः पृथक्। लोके यथा वाक्यार्थबोधार्थं संगतिः काचन अपेक्षिता, तद्वत् इत्युक्ते संगतिबोधनार्थं प्रमाणान्तरं वा किञ्चित् अपेक्षितं, तथा अत्र नास्ति। लोके यथा वर्तते तथा अत्रापि नापेक्षते इत्यभिप्रायः। वेदेऽपि लोकवत्, लोके तु संगत्यर्थं
अपेक्षा नास्ति इति यथा वर्तते तथैव वेदेपि लोकवत् नैव वाक्यार्थे संगतिः पृथक् ग्रहीतव्या ततो न ग्रहीतव्या वर्तते ततो वाक्यं प्रमाणं नैरपेक्ष्यतः निरपेक्षादेव वाक्यं प्रमाणं भवति इति समग्र अधिकरणस्य संग्रहः कृतः। इतः परम् अस्मिन् पादे अन्तिमम् अधिकरणं वेदापौरुषेयत्वाधिकरणम्। अस्मिन्नपि अधिकरणे पूर्वपक्षी वेदवाक्यस्य पौरुषेयत्वम् उक्त्वा अप्रामाण्यं कथयति। अतः अत्रापि अप्रामाण्यनिरूपणमेव पूर्वपक्षिणा साध्यं वर्तते इत्युक्त्वा आक्षेपकी संगतिः वर्तते। अत्रापि श्लोकद्वयम् अत्र संगृहीतं वर्तते। पौरुषेयं न वा वेदवाक्यं स्यात् पौरुषेयता काठकादिसमाख्यानात् वाक्यत्वाच्चान्यवाक्यवत् समाख्याध्यापकत्वेन वाक्यत्वं तु पराहतं तत्कर्तृनुपलम्भेन स्यात् ततो पौरुषेयता। एतेषु अधिकरणेषु संगतिः यद्यपि समाना तथापि युक्तिः पूर्वपक्ष युक्तिः भिन्ना भिन्ना वर्तते इति सम्यक् ज्ञातव्यम्। शब्दनित्यत्वाधिकरणे शब्दस्य अनित्यत्वम् उक्त्वा आगमस्य अप्रामाण्यं कथयति पूर्वपक्षी। पूर्वस्मिन् अधिकरणे तु संगति विषये सापेक्षत्वम् अस्ति इति कृत्वा सापेक्षत्वरूपम् अप्रामाण्यं बोधयति। पंचमे तु चोदनायाः इत्युक्ते वेद शब्दस्य संगतिग्रहः एव न भवति। कुतः तदर्थस्य धर्मस्य अलौकिकत्वात् इत्युक्त्वा अबोधकत्वरूपं सापेक्षत्वरूपम् अप्रामाण्यम् अकथयत्। ततः प्राक् चतुर्थे अधिकरणे तु न केवलम् आगमस्य धर्मे प्रामाण्यं किन्तु प्रत्यक्षादीनापि प्रामाण्यं वर्तते इति तस्य अभिप्रायः आसीत्। तथा च यद्यपि संगतिः समाना तथापि निरूपितः विषयः भिन्नः वर्तते। निरूपणार्थं युक्तिः अपि भिन्ना वर्तते। तत्सर्वं सूक्ष्म ईक्षणेन द्रष्टव्यं वर्तते। अधुना पादस्य अन्तिमम् अधिकरणं। तत्र पङ्क्तिः एवमस्ति। काठकं कौथुमं तैत्तिरीयकम् इत्यादि समाख्या तत्तद्वेद विषया लोके दृष्टा। लोके वेदे भाग संज्ञा एवं दृश्यते काठकम् इति। एवमेव लोके व्यवहारः अपि वर्तते। अरुणप्रश्नः काठकम् इत्येवं कौथुमम् इत्येवं व्यवहारः दृश्यते। तत्र काठकादि शब्देषु तद्धितप्रत्ययश्च एवं वर्तते। तेन प्रोक्तम् इत्यर्थे वर्तते। काठकम् इत्यत्र तद्धितप्रत्ययः। सः प्रत्ययः कीदृशम् अर्थं बोधयति। तेन प्रोक्तम् इत्यर्थे अयं तद्धितप्रत्ययः अत्र योजितः इति कृत्वा कठऋषिणा प्रोक्तम् इदम् इत्यर्थः अवगम्यते। तथा सति व्यासेन प्रोक्तं वैयासिकम् इतिवत् एवमेव भारतम् इत्यादाविव भारतम् इत्युक्ते किं भरतेन प्रोक्तमिदम् इत्यादाविव पौरुषेयत्वं प्रतीयते। किञ्च अधुना शब्दमर्यादामादाय पौरुषेयत्वं पूर्वपक्षिणा साधितम्। इतः परं पश्यन्तु। अनुमानं प्रमाणं प्रदर्शयति शब्दस्य पौरुषेयत्वे। किञ्च विमतं वेदवाक्यं पौरुषेयं कुतः हेतुः कः। वाक्यत्वात् कालिदासादिवाक्यवत्। कालिदासवाक्ये वाक्यत्वरूपहेतुः अपि अस्ति पौरुषेयत्वमपि वर्तते। इदं वाक्यं कालिदासेन रचितम् इति अस्माभिः उच्यते। तर्हि पुरुषनिर्मितत्वं तत्र वर्तते। वाक्यत्वरूपहेतुः अपि अस्ति। तस्मात् वेदः पौरुषेयः इति अत्र प्रमाणद्वयं प्रदर्शितं। शब्दमर्यादामादाय
काठकादि शब्देन पौरुषेयत्वम् अवगम्यते इति प्रतिपादितं किञ्च अनुमानं किञ्चित् प्रदर्शितम् इदं द्वयं खण्डनीयमस्ति सिद्धान्तिना सिद्धान्ती किं कथयति अध्ययन संप्रदाय प्रवर्तकत्वेन समाख्यायाः उपपत्तिः भवति समाख्या उपपद्यते कोऽर्थः सिद्धान्ती कथयति काठकमित्यत्र कठऋषिणा प्रोक्तम् इत्येव तत्र तद्धित प्रत्ययः योजितः अस्मिन्नेव अर्थे तद्धित प्रत्ययः योजितः इति न एवमपि वक्तुं शक्यते कठऋषिणा अधिकतया अस्य भागस्य अध्यापनं प्रचारः कृतः वर्तते तस्मात् काठकमिति संज्ञा उपपद्यते समाख्या उपपद्यते तदेव वदति अध्ययन संप्रदाय प्रवर्तकत्वेन समाख्या उपपद्यते तर्हि पूर्वपक्षिणा समाख्याया प्रदर्शिता पौरुषेयत्व साधनार्थं सा अधुना वादितम् इतः परम् अनुमानं वर्तते तस्य खण्डनं कर्तव्यम् कालिदासादिग्रन्थेषु तत्तत् सर्गावसाने कर्तारः उपलभ्यन्ते तथा वेदस्यापि पौरुषेयत्वे तत्कर्ता उपलभ्येत अत्र यद्यपि वाक्यरूपेण ग्रन्थरचना कृता वर्तते तथापि ग्रन्थकर्तुः अभिप्रायः एवं वर्तते भवता यः हेतुः वाक्यत्वरूपहेतुः प्रदर्शितः सः हेतुः सत्प्रतिपक्षितः इत्यभिप्रायः वर्तते यद्यपि तत् अनुमानरूपेण न प्रदर्शयति परन्तु तेषां ग्रन्थकर्तॄणां वाक्यं दृष्ट्वा स्पष्टम् अवगम्यते पश्यन्तु वेदः नित्यः अथवा प्रागभाव प्रतियोगितावच्छेदकाभाववान् प्रागभाव प्रतियोगितावच्छेदकत्वं कस्य भवति यः अनित्यः पदार्थः तस्य उदाहरणतया अत्र घटाभावः अस्ति इति चिन्तयामः अत्र विद्यमान अभावस्य प्रतियोगी घटः प्रतियोगितावच्छेदकः घटत्वम् एवं वक्तुं शक्यते पश्यन्तु कदाचिदपि आकाशत्वं प्रतियोगितावच्छेदकं न भवति कुतः आकाशस्य अभावः एव वक्तुं न शक्यः लोके नित्यः इति कृत्वा तर्हि नित्यपदार्थे प्रागभाव प्रतियोगितावच्छेदकत्वं नैव भवति इत्यागतम् अत एव अस्माभिः किं कर्तव्यं वेदः प्रागभाव प्रतियोगितावच्छेदका भाववान् इत्युक्ते नित्यः हेतुः कः अस्मर्यमानकर्तृकत्वात् आत्मवत् आकाशादिवत् यथा आकाशादौ कर्तृस्मरणं नास्ति तथा तत्र प्रागभाव प्रतियोगितावच्छेदकत्वमपि नास्ति तर्हि पश्यन्तु अधुना वाक्यत्वरूप हेतुः सत्प्रतिपक्षः जातः एतत् सर्वं मनसि निधाय एव ग्रन्थकारः वाक्यम् एवं वदति कालिदासादिग्रन्थेषु तत्तत् सर्गावसाने कर्तारः उपलभ्यन्ते तथा वेदस्यापि पौरुषेयत्वे तत्कर्ता उपलभ्येत तस्य स्मरणं स्यात् तर्हि कर्तुः अस्मरणरूपः यः हेतुः वर्तते तेन वेदस्य नित्यत्वं साधयितुं शक्यते इति तस्य अभिप्रायः तर्हि पूर्वोक्त अनुमानं पराहतं सत्प्रतिपक्षितः इत्यर्थः इति एकया रीत्या अनुमान प्रमाणस्य खण्डनं कृतम् अधुना प्रकारान्तरेण अपि वक्तुं शक्यते कथम् इत्युक्ते पश्यन्तु अत्र कः हेतुः पूर्वपक्षिणा उक्तः वाक्यत्वरूपहेतुः उक्तः सः हेतुः सोपाधिकः वर्तते कथम् इत्युक्ते पश्यन्तु यत्र यत्र वाक्यत्वं यत्र यत्र
पौरुषेयत्वं तत्र तत्र वाक्यत्वम् इति यत्र यत्र वाक्यत्वं तत्र तत्र पौरुषेयत्वम् इति तेन उक्तम्। परन्तु वाक्यत्वरूप हेतुः न पौरुषेयत्व साधकः। कुतः? तत्र जन्यज्ञानमूलकत्वम् उपाधिः भवति। यथा पर्वतः धूमवान् वह्नेः इति यत्र उच्यते तत्र वह्निरूपहेतुः धूमसाधकः न भवति। कुतः? तत्र आर्द्रयन्धनसंयोगरूप उपाधिः अपेक्षितः धूमं साधयितुं। तर्हि सोपाधिकत्वात् वह्निरूपहेतुः अप्रयोजकः भवति। अर्थात् धूमं साधयितुं वह्निरूपहेतुः अप्रयोजकः, साधयितुम् अशक्यः भवति, साध्य साधकः न भवति। तद्वत् प्रकृतस्थले वाक्यत्वरूप हेतुः जन्यज्ञानमूलक जन्यज्ञानमूलरूप सोपाधिकः वर्तते। जन्यज्ञानमूलकत्वम् उपाधिः, तादृश उपाधिसहितः अयं वाक्यत्वरूप हेतुः, तस्मात् सोपाधिकः अयं हेतुः। तर्हि वेदस्य पौरुषेयत्वं साधयितुम् अयं हेतुः न अलं भवति। तर्हि तेन उक्तेन अनुमानेन वेदस्य पौरुषेयत्वं न सिद्ध्यति। तर्हि पश्यन्तु, समाख्ययापि पौरुषेयत्वं न साधितम्, एवमेव अनुमानप्रमाणेनापि न साधितम्। तत्र बाधकं द्वयं प्रदर्शितं, सोपाधिकत्वं हेतोः एवं सत्प्रतिपक्षत्वं च अत्र निरूपितम्। न च उपलभ्यते इत्युक्ते कर्ता नोपलभ्यते। अतः वाक्यत्वरूप हेतुः प्रतिकूलतर्कपराहतः। प्रतिकूलतर्कपराहतः इत्युक्ते सत्प्रतिपक्षितः इत्येव अर्थः। तर्कः इत्युक्ते अनुमानम्। अनुमाने यः हेतुः सः सत्प्रतिपक्षितः वर्तते। तेन हेतुना, वाक्यत्वहेतुना यत् साध्यते तद् विरुद्धम् अन्येन हेतुना साध्यते इत्यर्थः। तदेव प्राचीनभाषया प्रतिकूलतर्कपराहतः इत्युच्यते। तस्मात् अपौरुषेयः वेदः। एवं रूपेण श्रमेण अपौरुषेयत्वं साधयित्वा किं प्रयोजनम् इति चेत् प्रयोजनं वदति, तथा सति पुरुषबुद्धिदोषकृतस्य अप्रामाण्यस्य अनाशङ्कनीयत्वात् विधिवाक्यस्य धर्मे प्रामाण्यं सुस्थं दृढं वर्तते। वेदस्य एवं रूपेण अपौरुषेयत्वं साधयित्वा किम् अस्माकं प्रयोजनमस्ति इति चेत्, पौरुषेयत्वे पुरुषकृत इत्युक्ते पश्यन्तु, यदि अग्निहोत्रं जुहुयात् स्वर्गकामः इति एकेन पुरुषेण उक्तं वाक्यं चेत् वयं किं चिन्तयामः? अनेन सत्यमुच्यते वा मिथ्या उच्यते वा? अस्मान् वञ्चयितुं किमपि उच्यते वा? अथवा अनेन अन्यथा दृष्टं भ्रमः वर्तते, अन्यथा वदति, अस्मान् वञ्चयितुं वदति, अथवा अस्यैव भ्रमः वर्तते, सम्यक् न जानाति किमपि वदति इति अस्माकं संशयाः भवेयुः। कुतः? पुरुषेण उच्यमानत्वात्। यदि सः आगमः नित्यः अपौरुषेयः तर्हि एतादृश दोषशङ्का एव न भवति। तदेव अत्र उच्यते, तथा सति अपौरुषेयत्वे सति पुरुषबुद्धिदोषकृतस्य इत्युक्ते यदि पौरुषेयं भवेत् तर्हि पुरुषेण बुद्ध्वा किल उच्यते, तर्हि तद्बुद्धिकृतदोषस्य अत्र आशंका भवेत्। अपौरुषेयत्वे तु तत् न भवति। पुरुषबुद्धिदोषकृतस्य अप्रामाण्यस्य अनाशङ्कनीयत्वात् विधिवाक्यस्य धर्मे प्रामाण्यं सुस्थं दृढं वर्तते इत्यभिप्रायः। अयं सर्वोऽपि विषयः श्लोकद्वयेन संगृहीतः। पौरुषेयं न वा वेदवाक्यं, पौरुषेयं पुरुषनिर्मितं न वा अपौरुषेयं वा वेदवाक्यम् इति संशयप्रदर्शनं स्यात् पौरुषेयता इति पूर्वपक्षः। कुतः? काठकादिसमाख्यानात्, समाख्यावशात् पौरुषेयत्वं कथयति। अग्रे अनुमानप्रमाणेन वाक्यत्वाच्चान्यवाक्यवत् एतावता पूर्वपक्षः प्रदर्शितः। इतः परं सिद्धान्तः समाख्याध्यापकत्वेन, समाख्या तु अध्यापकत्वेन प्रचुरप्रयोगादपि उपपद्यते इत्यर्थः।
वाक्यत्वं तु पराहतं हेत्वन्तरेण बाधितम्। तत्कर्तृनुपलम्भेन यदि पुरुषनिर्मितं स्यात् तर्हि तत्र कर्तुः उपलब्धिः कर्तृस्मरणं स्यात् नास्ति। तत्कर्तृनुपलम्भेन स्यात् भवेत् किं भवेत् ततः पौरुषेयता कर्तुः अस्मरणात् वेदस्य अपौरुषेयता स्यात् भवति इत्यर्थः। एवं रूपेण प्रथमपादे आगमः चोदना धर्मे प्रमाणं चोदना एव प्रमाणं न अन्यत् प्रमाणम् इति सम्यक् बहुभिः अधिकरणैः बह्वीभिः युक्तिभिः च निरूपितं वर्तते इति अत्र समापयामः। वागीशाद्याः सुमनसः सर्वार्थानामुपक्रमे यं नत्वा कृतकृत्याः स्युः तं नमामि गजाननं। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः।